श्री परमात्मने नमः। अथ पञ्चदशो अध्यायः। श्री भगवानुवाच। ऊर्ध्वमूलमधशाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रशस्ता सस्य शाखा गुणप्रवृद्धा विषय प्रबाला। अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्य हे तथोपलभ्यते नान्तो न चादिर्न च संप्रतिष्ठा। अश्वत्थमेनं सुरूढमूलमसङ्गशस्त्रेण दृढेन शित्वा। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवर्तकामः। द्वन्द्वैर्विमुक्तः सुखदुःखसंज्ञैर्गच्छन्ति अमूढा पदमव्ययं तत्। न तद्भासयते सूर्यो न शशांको न पावकः। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांचो जीवलोके जीवभूतः सनातनः। मनः षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चापि युत्क्रामतीश्वरः। गृहीत्वैतानि सञ्जाति वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुः सप्रसन्नञ्च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्ति आत्मनि अवस्थितं। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्ति अचेतसः। यदादित्यगतं तेजो जगद्भासयते अखिलं। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विधिमामकम्। गामाविश्य च भूतानि धारयाम्यहं ओजसा। पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणां देहमाश्रितः। प्राणापानं समायुक्तः पचामि अन्नं चतुर्विधम्। सर्वस्य चामहदीसनमिष्टो मतः स्मृतिर्ज्ञानमपोहनञ्च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहम्। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर इव च। क्षरः सर्वाणि भूतानि कूटस्थो अक्षर उच्यते। उत्तमः पुरुषस्तु अन्यः परमात्मेति उदाहृतः। यो लोकत्रयमाविश्य बिभर्ति अव्यय ईश्वरः। यस्मात् क्षरमतीतोऽहमक्षरादपि चोत्तमः। अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यो मामेव मसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रमिदमुक्तं मया नग। एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।